गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। मूकोऽपि जटिलदुर्गतिशोकोऽपि स्मरति यः क्षणं भवतीम् एको भवति स जन्तुर्लोकोत्तरकीर्तिरेव कामाक्षि। इदानीं दशमाध्याय निरूपणं यथामति क्रियते। इतः पूर्वं सप्तमे अध्याये इतः पूर्वं नवमे अध्याये ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतोमुखम् इति तत्र प्रतिपादितं। तदस्माभिः चिन्तितं च एकत्वेन पृथक्त्वेन च मामुपासते इति भगवान् वदति। एकत्वेनापि उपासते बहुत्वेनापि। तद् एकत्वं बहुत्वं नाम किम् इत्युक्तौ व्यष्टिसमष्टिभावः। अयं व्यष्टिसमष्टिभावः इदानीम् अध्यायद्वये निरूप्यते। प्रथमतः व्यष्टिरूपं निरूप्य तदनन्तरं समष्टिरूपमपि निरूप्यते। व्यष्टिः इत्युक्तौ विविधरूपेण दृष्टिः। एकस्यैव परमात्मनः विविधरूपेण दृष्टिः। समष्टिः इत्युक्तौ एकत्वदृष्टिः। अयं विषयः अग्रे अनन्तरम् एकादशे अध्याये इतोपि स्पष्टं निरूप्यते। इदानीं प्रथमतः अयं क्रमः कथम् आगतः एतावत्पर्यन्तमिति एकवारं परिशीलयामः। प्रथमतः अर्जुनस्य विषादेन भगवद्गीता आरब्धा। तदनन्तरम् उपदेशः कृष्णेन कृतः। तत्र प्रथमषट्के तावत् प्रथमतः अर्जुनस्य विषादनिरासाय साङ्ख्ययोगः एवं कर्मयोगः तदनन्तरं ध्यानयोगः इति रीत्या सर्वमपि यद्यद् जीवेन कर्तव्यं तत्सर्वं तत्र उपदिष्टम्। एवञ्च साधनाद्युपलक्षितं जीवस्वरूपं तत्र प्रथमे षट्के निरूपितम्। एवञ्च तत्र जीवस्य वास्तवं स्वरूपं यद्वर्तते तदपि सर्वत्र अध्यायेषु पूर्वं प्रतिपादितं वर्तते। यतः अर्जुनस्य देहात्मभावनावशादेव विषादः आगतः। ये मम बान्धवाः सन्ति ते मरिष्यन्ति इति धिया खलु तस्य विषादः आगतः। एवञ्च देहम् आत्मत्वेन विचिन्त्य देहनाशेन सर्वे नश्यन्ति इति तस्य विषादः आगतः। एतद् विषादनिराकरणाय तु आत्मा नाम कः इति तु निरूपणीयः वर्तते। एवञ्च आत्मतत्त्वमपि तत्र सर्वत्रापि अध्यायेषु भगवता निरूपितम्। आरम्भोऽपि तेनैव कृतः खलु। अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासून् अगतासूंश्च नानुशोचन्ति पण्डितः इति। एवञ्च अशोच्यान् अन्वशोचः। यत्र शोकः न कार्यः शोकस्य अवकाश एव नास्ति तत्र शोकं करिष्यसि इत्यारभ्य सर्वं तत्र आत्मतत्त्वं प्रतिपादितम्। आत्मा नाम कीदृशः वर्तते तत्र भावविकाराः केऽपि आत्मनि न भवन्ति। अच्छेद्योयमदाह्योयम् अक्लेद्यो शोष्य एव च इति रीत्या आत्मनः निर्विकारता प्रतिपादिता सर्वत्रापि। प्रथमतः तदेव साङ्ख्यतत्त्वं साङ्ख्ययोगः इति तत्र नाम स्थापितं भगवता। एवञ्च सर्वत्रापि आत्म नाम जीवात्मनः स्वरूपं निष्कृष्टचैतन्यस्वरूपं सर्वत्र अध्याये प्रतिपादितम् इति कृत्वा आद्यं षट्कं त्वं पदार्थनिरूपणम् इति कथ्यते। एवञ्च द्वितीयषट्के तावत् भगवतस्तत्त्वं प्रतिपादितं सर्वत्रापि। उपास्यः सः कथम् उपास्यः कः उपास्यः सः कः सः कथम् उपास्यः इति रीत्या भगवतः तत्त्वमेव द्वितीयषट्के उपपादितमिति कृत्वा द्वितीयषट्कं तत्पदार्थपरं वर्तते। एवञ्च तदनन्तरं पदार्थज्ञाने सति तदभेदज्ञानं विधीयते अन्तिमे षट्के। एवञ्च क्षेत्रज्ञञ्चापि मां विद्धि सर्वक्षेत्रेषु भारत इति जीवानुवादेन तत्र अभेदः प्रतिपाद्यते परमात्मा भेदः। एवं रीत्या
त्रिभिः षट्कैः तत्त्वं भगवता प्रतिपाद्यते। एवञ्च सद्यः वयं द्वितीयषट्के स्मः। द्वितीयषट्के तावत् तत्पदार्थनिरूपणं कर्तव्यं। तदेव एतावत्पर्यन्तं कृतं। प्रथमतः सगुणरूपेण उपदेशः कृतः, तेनैव उपक्रमः जातः, सगुणरूपेणैव उपदेशस्य उपक्रमः। तदनन्तरं तस्यैव ओङ्कारोपासनं विधाय नवमे अध्याये तु मायासंश्लेषस्वरूपेण विशिष्टस्य कारणत्वं तत्र प्रतिपादितम्। एवञ्च अध्यारोप अपवादन्यायेन शुद्धं तत्त्वं लक्षणया तत्रापि प्रदर्शितं, परोक्षरूपेण उपदिष्टं। माया विशिष्टस्य ईश्वरस्य जगत्कर्तृत्वम् उक्त्वा तदपवादेन शुद्धतत्त्वमेव तत्र प्रतिपादितं भवति। तदनन्तरञ्च प्रकृते माया विशिष्टे पुनः इतोपि साकारत्वमपि सम्पाद्य सर्वत्र भावेषु स एव द्रष्टव्यः इत्युपदेशः क्रियते। एवञ्च अद्वैतवेदान्ते ज्ञानोपायभूतेषु बहुषु प्रकारद्वयम् एवं दृश्यते। एकं तु सर्वात्मभावज्ञानं, द्वितीयं तु सर्वमिथ्यात्वज्ञानम्। उभयमपि अद्वैततत्त्वानुकूलमेव भवति, किन्तु ईषद् वैलक्षण्यं तत्र अनुभूयते। एकं तु सर्वं खल्विदं ब्रह्म इति, यत् सर्वं दृश्यते तद् ब्रह्मैव इति सर्वात्मभावः। द्वितीयं तु नेहना नास्ति किञ्चन इति सर्वमिथ्यात्वं। वस्तुतः उभयमपि द्वितीयाभावे एकत्वे एव पर्यवस्यति, किन्तु ईषद् वैलक्षण्यं भवति। यद् दृश्यते तद् ब्रह्मात्मना सत्यम् इति द्रष्टुं शक्यते, किन्तु ब्रह्मव्यतिरेकेण मिथ्यात्वं तु विवक्षितं, तद् नेहना नास्ति किञ्चन इत्यनेन सिद्ध्यति। तेन अन्ततो गत्वा अद्वयं पर्यवस्यति। इदानीं सर्वं खल्विदं ब्रह्म इति वक्तुं यः प्रकारः वर्तते तं प्रकारं सरलीकृत्य भगवता इदानीं दशमे अध्याये एवम् उपदेशः क्रियते। नाम सर्वत्र वस्तुषु भगवद्दृष्टिः कार्या। अतः प्रप्रथमतः एवं क्रियते, यत्र यद्वस्तु उत्कृष्टं दृश्यते महिमान्वितं तत्र भगवद्दृष्टिः कार्या इति। एवं क्रियमाणे सति क्रमशः सर्वात्मदृष्टिः आगच्छति। तत् एकादशाध्याये पर्यवस्यति। नाम सर्वत्र एकत्वदृष्टिः पर्यवस्यति इति। एवञ्च इदानीं दशमम् अध्यायम् एवम् इदानीं किञ्चित् परिशीलयामः। भूय एव महाबाहो शृणु मे परमं वचः, यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया इति भगवता एव आरम्भः क्रियते। भूयः वक्ष्यामि इति। भूयः इत्युक्तौ इतः पूर्वमिदम् उपदिष्टं वा इत्युक्तौ अवश्यम् उपदिष्टं। सप्तमे अध्याये जगत्कारणत्वम् उक्त्वा एवं जगत्कारणस्य तस्य महिमैव इदं सर्वम् इत्यादिकं सप्तमे अध्याये उक्तम्। एवं नवमे च अध्याये जगत्कारणत्वं तस्य महिमा इदं सर्वम् इत्यादिकम् उपदिष्टं। तथा उपदिष्टस्यैव इदानीं पुनः अनुवर्तनं करोति। अतः भूय एव महाबाहो इत्यारभ्य वदति। भूय एव महाबाहो शृणु मे परमं वचः, यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया। न मे विदुः सुरगणाः प्रभवं न महर्षयः, अहमादर्हि देवानां महर्षीणां च सर्वशः। भवतु, यदि पूर्वम् अध्यायद्वये यदि उक्तं तर्हि उक्तस्यैव पुनः आवर्तनं कुतः इत्युक्तौ देवाः अपि मत्तत्त्वं न जानन्ति। अतः तादृशस्य मम तत्त्वं ज्ञातुं पुनः पुनः श्रवणम् अवश्यं कर्तव्यमेव। अतः तत् वक्तुम् एवं भूय एव वक्ष्यामि। न मे विदुः सुरगणाः न प्रभवं न महर्षयः। कुतः ते न जानन्ति? यो माम् अहमादिर्हि देवानां महर्षीणां च सर्वशः। यतः तेषां सर्वेषाम् अहम् आदिभूतः, तेषां सर्वेषां कर्ता अस्मि। अत एव ते सर्वे मम प्रभवं न जानन्ति। प्रभवम् इत्यस्य व्याख्याद्वयं वर्तते। मम सामर्थ्यं न जानन्ति, प्रभवः सामर्थ्यं तन्न जानन्ति, अथवा मम उत्पत्तिकारणं किमिति न जानन्ति। यतः मम उत्पत्तिरेव नास्ति, अहमेव सर्वस्यापि आदिभूतः इति तत्र भगवान् वदति। एवं रीत्या यो माम् अजमनादिञ्च वेत्ति लोकमहेश्वरम् असम्मूढः समर्थ्येषु सर्वपापैः प्रमुच्यते।
एवं रीत्या मत्तत्वं यः साक्षात्कारेण जानाति सः मुक्तो भविष्यति, सर्वपाप्मा परित्यागेन मुक्तो भविष्यति इत्युक्त्वा तत्र यद्यदपेक्षितं परमात्मज्ञानाय तत्सर्वं परमात्मनः एव विभूतयः इति वक्तुं, परमात्मप्रसादादेव तत्सर्वं लभ्यते इति वक्तुम् एवम् उपक्रमते। बुद्धिर्ज्ञानमसम्मोहः, क्षमा सत्यं दमः शमः, सुखं दुःखं भवो भावो, भयञ्चा भयमेव च इत्यादिकं सर्वमपि आत्मज्ञानोपयोगी। इदं सर्वं तु परमात्मप्रसादादेव लभ्यते इति सद्यः वक्तव्यं। तत्र बुद्धिर्नाम अंतःकरणस्य सूक्ष्मवस्तु अवबोधनसामर्थ्यं, सूक्ष्मग्राहित्वं यद्वर्तते तदेव अत्र बुद्धिशब्देन उच्यते। एवञ्च ज्ञानमित्युक्तौ आत्मादिपदार्थानाम् अवबोधः, आत्मानात्मविवेकः इति अत्र ज्ञातुं शक्यते। च बुद्धिः नाम सूक्ष्मवस्तुग्रहणसामर्थ्यं, ज्ञानं नाम विवेकज्ञानं। तदनन्तरम् असम्मोहः, संशयादिराहित्यं, क्षमा सामर्थ्यं, क्षमता, द्वन्द्वक्षमता। एवं दमः नाम बहिरिन्द्रियनिग्रहः, शमः नाम अन्तरिन्द्रियनिग्रहः, सुखं दुःखं भवः, भवः नाम उत्पत्तिः, अभवः नाम मरणम्। एवं भयम् अभयम् इत्यादिकं सर्वं यद्यद् जीवविकारजातम् अत्र लोके उपलभ्यते तत्सर्वं मत्तः एव भवति, नाम ममैव महिमा इदं सर्वं वर्तते इति सः कथयति। भवतु अत्र कश्चन संशयः एवम् आगच्छति, यदि सर्वेपि देवाः ईश्वरादेव उत्पन्नाः, एवं जीवाः सर्वेपि यदि इन्द्रादयः देवाः नाम तेपि जीवविशेषाः, एवञ्च सर्वेपि जीवाः ईश्वरात् उत्पन्नाः, तेषां भवः अभावः इत्यादिकं सर्वम् ईश्वरादेव भविष्यति। तर्हि इदानीं तेषाम् ईश्वरेण सह कथम् अभेदः भविष्यति? यदि ते उत्पन्नाः, अयं तु अनादिः, तर्हि साध्यनाद्योः नयोः कथम् अभेदः स्यात् इति शङ्का तु भवत्येव। अतः तत्र एवम् अस्माभिः आलोचनीयम्। इतः पूर्वमेव बहुत्र तत् प्रतिपादितमेव। प्रप्रथमतः जीवस्य नाशराहित्यम् उक्त्वा द्वितीये अध्याये यद्यपि जीवः तत्र न नश्यति, जीवोपाधिभूतानां देहेन्द्रियादीनामेव नाशः, तन्नाशः एव आत्मनि आरोप्यते इति। एवं देहेन्द्रियादिगत जन्ममरणादिकं यथा आत्मनि आरोपितं तद्वदेव तद्गतभेदोऽपि जीवे आरोप्यते। अयमेव भेदः जीवपरमेश्वरयोः इदानीं दृश्यते, न तु वास्तविकः। यथा जन्ममरणादि न वास्तवम्, एवं भेदोऽपि न वास्तवः, परस्परजीवभेदो वा जीवपरभेदो वा न वास्तवः इति अत्र अनेन ज्ञातुं शक्यते। एतां विभूतिं योगञ्च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः। एवञ्च एतादृशं माहात्म्यं यद्वर्तते मम, तादृशं माहात्म्यं यः विजानाति, एवं योगञ्च यः विजानाति। को नाम अत्र योगः? योगो नाम अत्र सर्वज्ञत्वादिरूपं यत् सामर्थ्यं वर्तते, सृष्ट्यनुकूलं यत् सामर्थ्यं वर्तते, माया उपाध्यापादितं तदेव अत्र योगशब्देन कथ्यते। एवञ्च ईश्वरस्य सर्वप्रपञ्च सृष्टिसामर्थ्यं मायासादितं यद्वर्तते तादृशं योगं, तादृशमायावशात् जातञ्च इदं सर्वम् ईश्वरस्यैव महिमा इति यः जानाति सः सोऽविकम्पेन योगेन युज्यते नात्र संशयः। सः अवश्यं मुक्तो भविष्यति क्रमशः इति तत्र निरूप्य, मच्चित्ता मद्गतप्राणाः बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च। एवञ्च भवतु भगवतः ज्ञानम् अस्माकं जातं, भगवत्तत्त्वं ज्ञातं, कथं तेन अस्माकं लाभः भविष्यति, तेन अस्माकं कः लाभः, कथं भविष्यति मुक्तिः इत्युक्तौ अत्र एवं प्रतिपाद्यते। भगवत्तत्त्वं यदा ज्ञातं तदा तत् शाब्दं केवलं,
उपदेशमात्रात् परोक्षज्ञानं तज्जातम्। एवञ्च परोक्षज्ञानस्य तस्य यदा भक्तिसाहित्यम् आगच्छति, भक्तिसाहित्यं नाम तद्विषये ज्ञानविषये दृढता यदि आगच्छति तर्हि दृढीभूतस्य तस्य विषयस्य निदिध्यासनसाहित्येन तत् अवश्यम् अपरोक्षज्ञानरूपेण परिणमते। तादृश अपरोक्षज्ञाने सति स्वतः जीवः मुक्तो भविष्यति अज्ञाननाशपूर्वकम् इति अत्र प्रतिपादितः, अत्र विवक्षितः अयं विषयः। तदेव भगवान् अनन्तरम् एवं प्रतिपादयिष्यति। तेषामेवानुकम्पार्थम् अहम् अज्ञानजं तमः नाशयिष्याम्यात्मभावस्थः ज्ञानदीपेन भास्वता इति। अहं नाशयिष्यामि नाम कः अर्थः? यः मामुपेत्य मामाश्रित्य भवति तस्य अज्ञानम् अहं नाशयिष्यामि इति अत्र प्रकरणवशात् अर्थः न अवगम्यते। किन्तु मयि यः भक्तिभावः वर्तते, नाम जीवात्मैक्यरूपे प्रतिपाद्ये विषये दृढता यदि वर्तते तर्हि दृढीभूतः सः विषयः नाम तद्विषयकं ध्यानं निदिध्यासनरूपम् आत्मसाक्षात्कारं जनयित्वा तत्रैव तत्र आत्मसाक्षात्कारस्थितः एव अहं नाम वृत्तिरूपे चैतन्यरूपेण स्थितः एव अहम् अज्ञानं नाशयिष्यामि। तादृश अज्ञाननाशाय मुक्तो भविष्यति, नाशानन्तरं मुक्तः अवश्यं भविष्यति इति तत्र प्रतिपाद्य कण्ठतः अयमर्थः नागच्छति, तथापि प्रकरणतः अयमर्थः अवश्यं तत्र लभ्यते। एवम् इदं सर्वम् उक्त्वा तत्र भगवान् स्थापयति। तदनन्तरम् अर्जुनः एतावत्पर्यन्तं यद् भगवता प्रतिपादितं तत्सर्वं बुद्धौ स्मृत्वा इदं पूर्वं ऋषिभिः सह चर्चायां मया इदं सर्वं ज्ञातमेव, ज्ञातमपि सम्यक् नावगतं, कथमिदम् एवं जातं, सम्यक् अस्य ज्ञानं मे भवतु इति पुनः श्रवणादिकं कर्तुं भगवन्तम् एवं पृच्छति। परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम् आहुस्त्वां ऋषयः सर्वे देवर्षिर्नारदस्तथा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे। ते सर्वेपि भवदुक्तमेव विषयं कथयिष्यन्ति, ते सर्वेपि तत्सर्वं मया श्रुतञ्च, श्रुतमपि सम्यक् नावबुद्धम्। इदानीं पुनः तत् त्वन्मुखात् श्रुत्वा अहं सम्यक् ज्ञातुमिच्छामि। भवानेव त्वदीय विभूतिं कथयतु इति अर्जुनेन पृष्टः भगवान्। हन्तते कथयिष्यामि दिव्या ह्यात्मविभूतयः प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे इति आरभ्य सर्वत्रापि तत्तत्पदार्थेषु विविधरूपेण भिन्नभिन्नत्वेन भासमानेषु ममैव दर्शनं कुरु इति तत्र व्यष्टिसमष्टिभावः तत्र प्रतिपादितः। व्यष्टिवस्तुषु तत्र ममैव भगवतः एव उपासनं कर्तुं सः उक्तवान्। एवम् उक्त्वा च अन्ते नाम बहुष्वपि पदार्थेषु प्रथमतः सर्वत्र देहे हृदयदेशे विद्यमानेषु जीवेषु मामेव दर्शय इति जीवात्मभावे परमात्मभावम् उपदिश्य तदनन्तरं सर्वत्रापि परमात्मनः ध्यानं प्रतिपाद्य यद्यद्विभूतिमत्सत्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंशसम्भवम् इत्यादि रीत्या सर्वत्रापि व्यष्टिपदार्थेषु परमात्मभावना एव कर्तव्या इत्युक्त्वा अमुम् अध्यायं समापयति भगवान्। एतावत्पर्यन्तं संक्षेपतः अयम् अध्यायः मया प्रतिपादितः। इदानीम् अत्र स्थापयिष्यामि। तस्मै रामानुजाचार्य नमः परमयोगिने यः श्रुतिस्मृतिसूत्राणाम् अन्तर्ज्वरमशीशमत् पुण्याम्भोजविकासाय पापध्वान्तक्षयाय च श्रीमान् आविर्भूद्भूमौ रामानुजदिवाकरः।